इदानीमहं डल्लस् इति स्थाने अस्मि। अत्र टेक्सास् इति राज्ये अमेरिका मध्ये। तत्र अहं मम पितुः कनिष्ठा भगिन्याः पुत्रः अस्ति श्यामः, तेन सह आगतवान्। अद्य 2016 वर्षस्य जनवरी मासस्य 11 दिनाङ्कः। अत्र अहम् इदानीम् अस्मि। अत्र गुरुवायूरप्पन् मन्दिरमस्ति डल्लस् मध्ये। तत्र मलयाळकक्ष्या संस्कृतिकक्ष्या तु भवति प्रति भानुवासरे। श्यामस्य पत्नी संगीता, सा तु अत्र मलयाळभाषा कक्ष्यां स्वीकुर्वती अस्ति। अतः एव अत्र अहम् आगतवान्। पश्यतु, प्रायशः अत्र अमेरिका मध्ये केवलं डल्लास् नगर्यामेव शताधिक बालिका बालकाः आगत्य प्रति सप्ताहम् आगत्य मलयाळभाषा पठनं कुर्वन्तः सन्ति इति दृष्ट्वा महान् आनन्दः जातः। एते सर्वे भारतात् एव आगतवन्तः। तेषां मातापितरः, किन्तु अस्माकं संस्कृतेः कृते तेषां रुचिं पश्यतु, तेषां समर्पणभावं पश्यतु। प्रतिसप्ताहं ते तेषां पुत्रीणां अत्र कक्ष्यार्थं ते आनयन्ति। तदनन्तरं सर्वे लघुबालकाः एव, ते सर्वे अत्र मलयाळभाषां पठन्तः सन्ति। श्लोकपारायणं, श्लोकोच्चारणम्, अस्माकं संस्कृति अन्यसंस्कृतिविषयान् ते अत्र पठन्ति। अत्र तु सङ्गीता, अहं पूर्वमेव उक्तवान्, अत्र कक्ष्यां स्वीकुर्वती अस्ति। तस्याः भिन्नभिन्नकक्ष्याः सन्ति, किन्तु प्रातःकाले अत्र 10 आरभ्य 11 अत्र मलयाळभाषा कक्ष्या भवति। अतः एव सा अत्र आगच्छति प्रतिसप्ताहम्। अहं पुरतः स्थित्वा एकवारं सर्वेषां चित्रं पुनः दर्शयिष्यामि। अत्र कक्ष्या इदानीमेव अभवत्। इदानीं छात्राः बहिः गच्छन्ति। पङ्क्तिमध्ये स्थित्वा बहु सम्यक् रीत्या अत्र पश्यतु, तेषाम् अत्र व्यवस्था सर्वम्। इदानीं तु एक बैच अभवत्, द्वितीय बैच किञ्चित् अहं चिन्तयामि ज्येष्ठबालिका आगमनम् अत्र इदानीं भवति। लघु कनिष्ठबालकाः इदानीम् इतः बहिः गच्छन्तः सन्ति। एतादृशं सम्यक् व्यवस्था अत्र गुरुवायूरप्पन् मन्दिरे अस्ति। केरला हिन्दू सोसैटी आफ् नार्त् टेक्सास् इति सङ्घटनायाः नाम। अत्र 1985 आरभ्य ते कार्यं कुर्वन्तः सन्ति, किन्तु गुरुवायूरप्पन् मन्दिरं तद् तु 2010 आरभ्य अत्र सम्यक् मन्दिरमस्ति। तत्रापि अहं गत्वा इदानीं दर्शनं कृतवान् एव। इदानीं छात्राः सर्वे बहिर्गतवन्तः। समीपे एव गुरुवायूरप्पन् मन्दिरमस्ति, किन्तु इदानीं गुरुवायूरप्पन् मन्दिरे पूजां सर्वं अहं दृष्टवान्, दर्शनमपि कृतवान्, किन्तु तत्र तु इदानीम् अनुमतिः नास्ति मन्दिरस्य अन्तः गत्वा चलनचित्रार्थं छायाचित्रार्थं।
बहिः सम्यक् रीत्या वाहन कार्यस्य कृते वाहन पार्किङ्ग् कृते अपि सम्यक् व्यवस्था अस्ति। सम्यक् एव बहु सम्यक् स्थानं 2010 मध्ये पूर्वमेव उक्तवान् मन्दिरस्य उद्घाटनम् अभवत्। तस्मात् पूर्वं तु तेषां भजनासमितिः सर्वम् आसीत्, किन्तु मन्दिरस्य उद्घाटनम् अभवत् 2015 मध्ये, इत्युक्ते 15-द्विसहस्रतमे वर्षे एव। 2010 आरभ्य मन्दिरस्य कार्यार्थं धनसमाहरणं, धनसङ्कलनं, विग्रहनिर्माणं सर्वम् अभवत्। केरलातः एव ते विग्रहस्य आनयनं कृतवन्तः। तत्र तु विग्रहस्य निर्माणस्य अनन्तरम् 8,000 मन्दिराणि तत्र विग्रहदर्शनं कृत्वा तदनन्तरमेव डल्लासं प्रति ते विग्रह आनयनं कृतवन्तः। तदनन्तरं स्थापनां कृतवन्तः। बहु सम्यक् मन्दिरमेव। तत्र मन्दिरस्य अन्तः काळीप्रतिष्ठा अस्ति, शिवप्रतिष्ठा अस्ति, गणपतिप्रतिष्ठा अस्ति। तदनन्तरं स्वामी अय्यप्पनः प्रतिष्ठा अपि अस्ति। मन्दिरे तु मुख्यविग्रहं गुरुवायूरप्पन् विग्रहमेव, इत्युक्ते कृष्णप्रतिष्ठा एव। प्रसादः गुरुवायूरप्पन् मन्दिरसमीपात् अहं डल्लास् इति स्थाने अस्मि इदानीं। पूर्वमेव उक्तवान् मलयाळकक्ष्यानन्तरं तेषां संस्कृतिकक्ष्या अस्ति। इत्युक्ते ते सर्वे बालिकाः इदानीं मन्दिरस्य अन्तः गत्वा तेषां भजनाकक्ष्या अस्ति। एकहोरा भजनाकक्ष्या। तत्र गत्वा अहं सम्यक् सर्वं श्रुतवान् एव, किन्तु तत्र छायाचित्रस्य, चलनचित्रस्य च अनुमतिः नास्ति। अतः तत्र चलनचित्रं कर्तुं न शक्नोमि, अतः न कृतवान् एव। तत्र अनुमतिः नास्ति, अहमपि न कृतवान्। बहु सम्यक् रीत्या अत्र सर्वं सज्जीकरणं, 100,000 बालिकानां भजना अभ्यासः तत्र भवति। एतत् सर्वं दृष्ट्वा महान् आनन्दः जातः। भारतात् बहिः आगत्य अत्र अस्माकं भारतीयजनानाम् इच्छा अस्ति, यदि एतत् तेषां पुत्राणाम् अपि एतादृशम् अस्माकं संस्कृतेः कृते रुचिः भवेत् इति। अतः एव एतत् सर्वं ते इदानीं प्रयत्नं कुर्वन्तः सन्ति। इदानीमहम् इतः गच्छामि। मया सह अस्ति श्याम महोदयः, येन सह एव अहम् अत्र आगतवान्। इदानीं श्यामः मम प्रतीक्षां कुर्वन् अस्मि।